समुद्रे किमस्ति ओ कुत्र अस्ति भवत्याः पादरक्षा नूतनां पादरक्षां स्वीकरिष्यति पादरक्षा लब्धा भो पादरक्षा त्रिंशत् रूप्यकाणि एकम् एकं वदतु संस्कृते एव वदतु QR कोड् नास्ति अत्र त्रिंशत् रूप्यकाणि त्रिंशत् रूप्यकाणि वर्तते हेल्प् मम नाम वदतु मम नाम प्रज्वलः भवतः प्रज्वलः मम नाम मेरा नाम मम नाम प्रज्वलः भवतः नाम किम् आपका नाम क्या है मम नाम रवि रवि भवत्याः दन्ते एतत् गच्छति पुनः तत्र कीटानि आगच्छन्ति रात्रौ दन्तधावनं कर्तव्यं दन्तधावनं करणीयम् सम्यक् मम कृते पानीपुरि अपि तत्र पश्यन्तु सर्वे भग्नं जायते इति मम चिन्ता कुत्र गोल्गप्पा पानीपुरि बहु एकस्य कति रूप्यकाणि विंशति रूप्यकाणि कथमस्ति सम्यक् सुन्दरम् उदरपोषणम् स्थापयितुमपि न शक्यते तावदधिकमस्ति अपेक्षते वा अस्तु मम कृते बुभुक्षा जायमानं वर्तते नदीतीरे किमस्ति कत्र कुत्र ओ समुद्रतीरे अत्र सुम् किम् आसीत् तत् ओ तत् आम् अस्माकं नृत्यगुरुः अस्ति एषा अम्बिका किं भवतः प्रदर्शनेन पश्यन्तु सर्वे ओ तत्र कर्कटकः अपि अस्ति भो धनं लब्धं तर्हि कस्य धनं फोटो पश्यन्तु अड्रेस् अस्ति वा पश्यन्तु किमपि सङ्केतः तर्हि कथं किं कुर्मः वीडियो आन् अस्ति इति एवं सर्वं वदति
फर्स्ट लब्धम् अस्ति तर्हि किं करोति कोणार्क् सूर्यमन्दिरम् ए अपसरोत्तरे एवमस्ति सः संस्कृतेनैव हसति सः अयो बहु सुन्दराणि सन्ति कलाकृतिः बहु सुन्दरम् अत्र पश्यन्तु सर्वे छत्रमस्ति तस्य विशिष्टं वर्तते तत् कुत्रापि न अटति पश्य शोभा पाषाणखण्डैः कृतस्य अस्य देवालयस्य रम्यः खलु कोणार्क् परिसरः मन्दिरमेव प्रविशामः मन्दिरस्य अन्तः प्रवेशः नास्ति किल अस्तु मथुरानगरे पौरा सर्वे चेलाम्भूषाम् च मलिनाम् जाताम् स्वच्छीकर्तुम् यच्छन्त्यस्मभ्यम् रजका सर्वे मिलिता भूत्वा शुभ्रम् करवाम स्वच्छम् कृत्वा तेषाम् वस्त्रम् काले यच्छाम